श्री गुरुचरित्रातला अध्याय 49 मध्ये संस्कृतमधील गुरुगीता आहे, जी शंकराने पार्वतीला सांगितलेली आहे. श्री गणेशाय नमः. श्री गुरुगीता प्रारंभ. ओम अस्य श्री गुरु गीता स्तोत्र मंत्रस्य भगवान सदाशिव ऋषिः नानाविधानि छन्दांसि श्री गुरु परमात्मा देवता हम बीजं सह शक्तिः क्रौं कीलकं श्री गुरु प्रसाद सिद्ध्यर्थे जपे विनियोगः. ओम हम साम सूर्यात्मने अंगुष्ठाभ्यां नमः. ओम हम सीं सुमात्मने तर्जनीभ्यां नमः. ओम हम सुम निरंजनात्मने मध्यमाभ्यां नमः. ओम हम सैं निराभासात्मने अनामिकाभ्यां नमः. ओम हम संवदनु सूक्ष्मात्मने कनिष्ठिकाभ्यां नमः. ओम हम साव्यक्तात्मने करतलकरपृष्ठाभ्यां नमः. ओम हम सां सूर्यात्मने हृदयाय नमः. ओम हम सीं सुमात्मने शिरसि स्वाहा. ओम हम सुम निरंजनात्मने निशिखायै वषट्. ओम हम सैं निराभासात्मने कवचाय हुम्. ओम हम संवदनु सूक्ष्मात्मने नेत्रत्रयाय वषट्. ओम हम सः अव्यक्तात्मने अस्त्राय फट्. ओम ब्रह्मपूर्वस्वरोमिति दिग्बन्धः अथ ध्यानम्. हंसाभ्यां परिवृत्तपत्रकमलैर्दिव्ये जगत्कारणैर्विश्वोत्कीर्णमनेकदेहनिलयै स्वच्छन्दमात्मेच्छया तद्योतं पदशाम्भवं तु चरणं दीपाङ्कुरुग्राहिणं प्रत्यक्षाक्षरविग्रहं गुरुपदं ध्यायेद्विभुं शाश्वतं. मम चतुर्विधपुरुषार्थसिद्ध्यर्थे जपि विनियोगः. सूत उवाच. कैलासशिखरे रम्ये भक्तिसन्धाननायकं प्रणम्य पार्वती भक्त्या शङ्करम् पर्यपृच्छत. श्रीदेवी उवाच. ओम नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रदिहि मे. केन मार्गेण भूस्वामिन् देहि ब्रह्ममयो भवेत् त्वं कृपां कुरु मे स्वामिन् नमामि चरणो तव. ईश्वर उवाच. मम रूपासि देवी त्वं त्वत्प्रीत्यर्थं वदाम्यहं. लोकोपकारः कः प्रश्नो न केनापि कृतः पुरा. दुर्लभं त्रिषु लोकेषु तृशृणुष्व वदाम्यहं. गुरुं विना ब्रह्मणान्यत् सत्यं सत्यं वरानने. वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिविद्या च स्मृतिरुच्चाटनादिकं. शैवशाक्तागमादीनि अन्यानि विविधानि च अपभ्रंशकराणि ह जीवानां भ्रान्तचेतसां. यज्ञोऽमृतं तपोदानं जपस्तीर्थं तथैव च गुरुतत्त्वं विज्ञाय मूढास्ते चरति जनः. गुरुबध्यात् बुद्ध्यात् मनो नान्यत् सत्यं सत्यं न संशयः. अल्लाभातं प्रयत्नस्तु कर्तव्यो हि मनीषिभिः. गूढविद्या जगन्माया देहि चाज्ञानसम्भवा उदय स्वप्रकाशेन गुरुशब्देन कथ्यते. सर्वपापविशुद्धात्मा श्रीगुरुपादसेवनात् देहि ब्रह्म भवेत् तस्मात् तत्कृपार्थं वदामि ते. गुरुपादाम्बुजं स्मृत्वा जलं शिरसि धारयेत् सर्ववितीर्थावगाहस्य सम्प्राप्नोति न फलं नरः. शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसां गुरुपादोदकं सम्यक् संसारानवतारकम्. अज्ञानमूलहरणं कर्म विवाह निवारणं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत्. गुरुपादोदकं पीत्वा गुरुरुच्छिष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरुमन्त्रं सदा जपेत्. काशीक्षेत्रं तन्निवासु जाह्नवी चरणोदकं गुरुर्विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चितं. गुरुः पादोदकं यत्तु गया आसौ सौक्षयो वटः. तीर्थराजः प्रयाग च गुरुमूर्ते नमो नमः. गुरुमूर्तिं स्मरे नित्यं गुरुनाम सदा जपेत्. गुरुराज्ञां प्रकुर्वीत गुरुरन्नं भावयेत्. गुरुवक्त्र स्थितं ब्रह्म प्राप्यते तत्प्रसादतः. गुरुर्ध्यानं सदा कुर्यात् कुलस्त्री स्वपतेर्यथा. स्वाश्रमं च स्वजातिं च स्वकीर्तिपुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुरन्नं भावयेत्. अनन्या चिन्तयन्तु मां सुलभं बलं परमं पदं तत्समात् सर्वप्रयत्नेन गुरुराधनं कुरु. त्रैलोक्य स्फुटवक्तारो देवाद्यसुरपन्नगाः गुरुवक्त्र सिद्धा विद्या गुरुभक्त्या तु लभ्यते. गुकार स्वन्दकारस्य ऋकारोस्तेज उच्यते. अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयाः. गुकारः प्रथमो वर्णो मायादिगुणभासकाः. ऋकारो द्वितीयो ब्रह्म माया भ्रान्तिविनाशनम्. एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभं. हा हा हु हु गणेश्चैव गन्धर्वैश्च प्रपूज्यते. ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः परम्.
आसनं शयनं वस्त्रं भूषणं वाहनादिकं साधकेन प्रदातव्यं गुरुसन्तोषकारकं गुरोराधनं कार्यं स्वजीवित्वं निवेदयेत् कर्मणा मनसा वाचा नित्यम् आराधयेत् गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरमिन्द्रियं प्राणं सद्गुरुभ्यो निवेदयेत् आत्मधारादिकं सर्वं सद्गुरुभ्यो निवेदयेत् क्रोमी कीट भस्मविष्टा दुर्गन्धि मलमूत्रकं श्लेष्मरक्तं त्वचामासं वञ्चयन्न वरानने संसार वृक्षमारूढाः पतन्तो नरकार्णवे येन चैवोदद्धृताः सर्वे तस्मै श्रीगुरुवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुरेव परब्रह्म तस्मै श्रीगुरुवे नमः। हेतवे जगदामेव संसारार्णवसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। त्वं पिता त्वं च मे माता त्वं बन्धुस्त्वं च देवता संसारप्रतिबोधार्थं तस्मै श्रीगुरुवे नमः। यत्सत्येन जगत्सत्यं यत्प्रकाशेन भाति तत् यदानन्देन नन्दन्ति तस्मै श्रीगुरुवे नमः। यत्स्थित्या जगत्सत्यमिदं यद्भाति भानुरूपतः प्रियं पुत्रादि यत्कृत्या तस्मै श्रीगुरुवे नमः। येन चेतयते हितं चित्तं चेतयते नयं जाग्रत् स्वप्न सुषुप्त्यादि तस्मै श्रीगुरुवे नमः। यस्य ज्ञानादिदं विश्वं न दृश्यं भिन्नभेदताः सदैकरूपरूपाय तस्मै श्रीगुरुवे नमः। यस्य मतं तस्य मतं मतं यस्य न वेदसाः अनन्यभावभावाय तस्मै श्रीगुरुवे नमः। यस्य कारणरूपस्य कार्यरूपेण भाति यत्कार्यकारणरूपाय तस्मै श्रीगुरुवे नमः। नानारूपमिदं सर्वं न केनाप्यस्ति भिन्नता कार्यकारणता चैव तस्मै श्रीगुरुवे नमः। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं सर्वतापद्भ्यः श्रीगुरुं प्रणम्याम्यहम्। शिवे क्रुद्धे गुरुस्त्रादा गुरु क्रुद्धे शिवो नहि तत्समात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत्। वन्दे गुरुपदद्वन्द्वं वाङ्निश्चित्तगोचरं श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम् उकारं च गुणातीतं ऋकारं पूर्ववर्जितं गुणातीतस्वरूपं च यो दद्यात् गुरुस्मृतः। अत्रिनेत्रः सर्वसाक्षी चतुर्बाहुरच्युताः अचतुर्वदनो ब्रह्मा श्रीगुरुः गदितः प्रिये अयं मयाञ्जलिर्बद्धो दयासागरवृद्धये यदनुग्रहतो चन्तुश्चित्रसंसारमुक्तिभाक् श्रीगुरोः परं रूपं विवेकचक्षुषोऽमृतं मन्दभाग्यान् पश्यन्ति अन्धः सूर्योदयं यथा श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्य दिशे नमस्कृत्य कुर्याद् भक्त्या प्रतिदिनं प्रिये तस्य दिशे सततं अंजलिरेशे आर्ये प्रक्षिप्यते मुखरितो मधुपैर्भृश्च जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वोदय प्रलय नाटक नित्यसाक्षी श्रीनाथादि गुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीत्रयं शाम्भवं वीरेशाष्टचतुष्कषष्टितमकं वीरावलिपञ्चकं श्रीमन्मालिनी मन्त्रराजसहितं वन्दे गुरुमण्डलम्। अभ्यस्ते सकले सुदीर्घमनिर्लैव्याभिप्रदे दुष्कुरैः प्राणायामशतैरेनेककरणैर्दुःखात्मकैर्दुर्जयैः यस्मिन्नभ्युदिते विनश्यति बलिवायुः स्वयं तत्क्षणात् प्राप्तुं तत्सहजं स्वभावमनिशं सेवध्वमेकं गुरुम्। स्वदेशिकस्यैव शरीरचिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं स्वदेशिकस्यैव च नामकीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं यत्पादरेणुकणिका कापि संसारवारिदेः सेतुबन्धायते नाथं देशिकं तमुपास्महे यस्मादनुग्रहं लब्ध्वा महदज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये पादाभ्यं सर्वसंसारदावानलविनाशकं ब्रह्मरन्ध्रे सिताम्बुजमध्यस्थं चन्द्रमण्डले अघटादित्रिरेखाब्जसहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत्यन्मध्यगं गुरुं सकलभुवनसृष्टिकल्पिता शेषपुष्टिर्निखिलनिगमदृष्टिः सम्पदां व्यर्थदृष्टिः अवगुणपरिमाश्रिस्तत्पदार्थैकदृष्टिर्भवगुणपरमेष्टिः मोक्षमार्गैकदृष्टिः सकलभुवनरङ्गस्थापना स्तम्भयष्टिः सकरुणरसवृष्टिः सत्त्वमाला समष्टिः सकलसमयसृष्टिः सच्चिदानन्ददृष्टिः निवसतु मयि नित्यं श्रीगुरोर्दिव्यदृष्टिः।
अग्निशुद्धसमन्तात् ज्वालापरिचकाधीया मन्त्रराजमेवं मन्ये अहर्निशं पातु मृत्युतः तदेजति तन्नेजति तद्दूरे तत्समीपके तदनन्तरस्य सर्वस्य तदु सर्वस्य बाह्यतः अजोऽहम् अजरोऽहं च अनादिनिधनं निधनः स्वयं अविकारचिदानन्द अणीयान् महतो महान् अपूर्वाणां परं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दमव्ययं श्रुतिः प्रत्यक्षमैतीह्यमनुमानश्चतुष्टयं यस्य चात्मतपो वेद देशिकं च सदा स्मरन् मननं यद्भवं कार्यं तद्वदामि महामते साधुत्वं च मया दृष्ट्वा त्वयि तिष्ठति साम्प्रतम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तद्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यस्तस्मै श्रीपरं गुरवे नमः यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं य एव सर्वसम्प्राप्तिर्तस्मै श्रीगुरुवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं चैव तथा चैव चराचरं व्याप्तं येन जगत्सर्वं तस्मै श्रीगुरुवे नमः ज्ञानशक्ति समारूढस्तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदाता यस्तस्मै श्रीगुरुवे नमः अनेक जन्म संप्राप्त सर्वकर्म विदाहिने स्वात्मज्ञान प्रभावेण यस्तस्मै श्रीगुरुवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वं ज्ञानात् परं नास्ति तस्मै श्रीगुरुवे नमः मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्रीगुरुवे नमः ध्यानमूलं गुरोर्मूर्तिर्पूजामूलं गुरोपदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरुकृपा गुरुराधीरणादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरुवे नमः सप्तसागरपर्यन्ततीर्थस्नानादिकफलं गुरोरङ्घ्रिपयो बिन्दुसहस्रांशेन दुर्लभं हरोरुष्टे गुरुस्त्राता गुरुरुष्टेन कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत् गुरुरेव जगत्सर्वं ब्रह्म विष्णुशिवात्मकं गुरुः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं ज्ञानं विज्ञानसहितं लभ्यते गुरुभक्तिताः गुरुः परतरं नास्ति ध्येयोऽसौ गुरुमार्गिभिः यस्मात् परतरं नास्ति नेति नेति इति वैश्रुतिः मनसा वचसा चैव नित्यम् आराधयेत् गुरुम् गुरुः कृपाप्रसादेन ब्रह्म विष्णु सदाशिवः समर्था प्रभुवादौ च कैवल्यं गुरुसेवया देवकिन्नरगन्धर्वाः पितरा यक्षचारणाः मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिं माङ्कारगर्भेण तपो विद्याबलान्वितः संसारकुहरावर्ते घटयन्त्रे यथा घटः न मुक्ता देवगन्धर्वाः पितरो यक्षकिन्नराः ऋषयः सर्वसिद्धाश्च गुरुसेवा पराङ्मुखः ध्यानं शृणु महादेवी सर्वानन्दप्रदायकं सर्वसौख्यकरं नित्यं भुक्तिमुक्तिविधायकं श्रीमत्परं ब्रह्मगुरुं स्मरामि श्रीमत्परब्रह्मगुरुं वदामि श्रीमत्परब्रह्मगुरुं नमामि श्रीमत्परब्रह्मगुरुं भजामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं तन्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्म नमाम्यहं हृदम्बोजे कर्णिकमध्य संस्थे सिंहासनसंस्थितदिव्यमूर्तिं ध्यायेत् गुरुं चन्द्रकलाप्रकाशं चित्पुस्तकाभीष्टवरं ददानं श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं सान्द्रकृपानिधानम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमिड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि यस्मिन् सृष्टिस्थितिध्वंस निग्रहानुग्रहात्मकं कृत्यं पञ्चविधं शश्वद्भासते तं नमाम्यहं प्रातः शिरसि शुक्लाब्जैं द्विनेत्रं द्विजं द्विभुजं गुरुं वराभययुतं शान्तं स्मरेत्तं नामपूर्वकम् न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 इदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं मम शासनतो मम शासनतो मम शासनतो मम शासनतः एवं विधं गुरु ध्यात्वा ज्ञानमुत्पद्यते स्वयं
तत्सद्गुरुप्रसादेन मुक्तः मिति भावयेत् गुरुदर्शितमार्गेण मनः शुद्धिं तु कारयेत् अनित्यं खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरं ज्ञेयं सर्वस्वरूपं च ज्ञानं च मन उच्यते ज्ञानज्ञेयसमं कुर्यान्नान्यः पन्था द्वितीयकः एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकं घोरं यावत् चन्द्रदिवाकरो यावत् कल्पान्तको देहस्तावदेव गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञै शिष्ये कथञ्चन गुरोरग्रे न वक्तव्यं सत्यं च कदाचन गुरुं त्वं कृत्य हुङ्कृत्य गुरुं निर्जित्य वादताः अरण्य निर्जले देशे स भवेत् ब्रह्मराक्षसाः मुनिभिः पन्नगैर्वापि सूरैर्वा शापितो यदि कालमृत्यो भयाद्व्यापी गुरुरक्षति पार्वती अशक्ता हि सुराद्याश्च अशक्ता मुनयस्तथा गुरुशापेन ते शीघ्रं क्षयं यान्ति न संशयः मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयं स्मृतिवेदार्थवाक्येन गुरु साक्षात् परं पदं श्रुति स्मृत्यविज्ञाय केवलं गुरुसेवकाः ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणाः नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं सर्वं ब्रह्म निराभासं दीपो दीपान्तरं यथा गुरुकृपाप्रसादेन आत्मारामं निरीक्षेत् अनेन गुरुमार्गेण स्वात्मज्ञानं प्रवर्तते ब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं वन्देऽहं सच्चिदानन्दं भेदातीतं सदा गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं परात्परतरं ध्येयं नित्यमानन्दकराकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फटिकप्रतिमारूपं दृश्यते दर्पणे यथा तथात्मनि चिदाकारमानेदं स्वहमित्युत अंगुष्ठमात्रपुरुषं ध्यायतश्चिन्मयं हृदि यत्र स्फुरति भावो यः शृणुतं कथयाम्यहम् अगोचरं तथा गम्यं नामरूपविवर्जितं निःशब्दं त्वदिजानीयात् स्वभावं ब्रह्म पार्वती यथा गन्धा स्वभावेन कर्पूरकुसुमादिषु शीतोष्णाद्विस्वभावेन तथा ब्रह्म च शाश्वतं स्वयं तथा विदो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटभ्रमरवत्तत्र ध्यानं भवति तादृशं गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तो सौ नात्र संशयः स्वयं सर्वमयो भूत्वा परं तत्त्वं विलोकयेत् परात् परतरं नान्यत् सर्वमेतन्निरालयं तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितम् एकाकी निःस्पृहः शान्तस्तिष्ठासीत् तत्प्रसादतः लब्धं वा नथ लब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टचेतसा सर्वज्ञपदमित्याहुर्देहि सर्वमयो बुधः सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठति सुपि स देशः पुण्यभाजनम् मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया उपदेशस्तदा देवी गुरुमार्गेण मुक्तिदाः गुरुभक्तिस्तदा ध्यानं सकलं तव कीर्तितम् अनेन यद्भवेत् कार्यं तद्वदामि महामते लोकोपकारकं देवी लौकिकं तु न भावयेत् लौकिकात् कर्मणो यान्ति ज्ञानहीना भवानमम् अज्ञाने तु भावयेत् सर्वं कर्म निष्कर्म यत्कृतम् इदं तु भक्तिभावेन पठते शृण्यते यदि लिखित्वा तत्प्रदातव्यं ज्ञानं दक्षिणया सह गुरुगीतात्मकं देवी शुद्धतत्त्वं मयोदितं भवव्याधिविनाशार्थं स्वयमेव जपेत् सदा गुरुगीताक्षरैकं दूरमन्त्रराजमिमं जपेत् अन्ये च विविधा मन्त्राः कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापप्रशमनं सर्वदारिद्र्यनाशनं कालमृत्युभयहरं सर्वसङ्कटनाशनं यक्षराक्षसभूतानां चौरव्याघ्रभयापहम् महाव्याधिहरं सर्वं विभूतिसिद्धिदं भवेत् अथवा मोहनं वचं स्वयमेव जपेत् सदा कुशैर्वा दुर्वया देवी आसने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसाः ध्येयं शुक्लं च शान्त्यर्थं वश्ये रक्तासनं प्रिये अभिचारि कृष्णवर्णं पीतवर्णं धनागमे उत्तरे शान्तिकामस्तु वश्ये पूर्वमुखो जपेत् दक्षिणे मारणं प्रोक्तं पश्चिमे च धनागमः मोहनं सर्वभूतानां बन्धमोक्षकरं भवेत् देवराजप्रियकरं सर्वलोकवशं भवेत् सर्वेषां स्तमनकरं गुणानां च विवर्धनं दुष्कर्मनाशनं चैव सुकर्म सिद्धिदं भवेत्
असिद्धं साधेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकं सर्वशान्तिकरं नित्यं तथा वन्द्या सुपुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यदायकं सदा आयुरारोग्यम् ऐश्वर्यं पुत्रपौत्रप्रवर्धनम् अकामतः श्रीविधवा जपान् मोक्षमवाप्नुयात् अवैधव्यं सकामातु लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेच्छापहारकं सर्वबाधा प्रशमनं धर्मार्थकाममोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं कामितस्य कामधेनुः कल्पना कल्पपादपाः चिन्तामणिश्चिन्तितस्तस्य सर्वमङ्गलकारकं मोक्षहेतुर्जपर्नित्यं मोक्षश्रियं वाप्नुयात् भोगकामो जपेद्यो वै तस्य कामफलप्रदं जपेच्छाक्तश्च सौरश्च गाणपत्यश्च वैष्णवाः शैवस्य सिद्धिदं देवी सत्यं सत्यं न संशयाः अथ काम्य जपे स्थानं कथयामि वरानने सागरे वा सरित्तीरे अथवा हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटे च धार्तृमूले वा मठे वृन्दावने तथा पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतं समाचरेत् श्मशाने वयभूमौ तु वटमूलान्तिके तथा सिद्ध्यन्ति दौतरे मूले च्यूतवृक्षश्च सन्निधौ गुरुपुत्रो वरं मूर्खस्तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपांसि च संसारमलनाशार्थमवपाशनिवृत्तये गुरुगीताम्बसि स्नानं तत्त्वज्ञः कुरुते सदा स एव च गुरुः साक्षात् सदा सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशयाः सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रे पीठे वसन्ति हि आसनस्थः शयानो वा गच्छन् तिष्ठन् वदन्नपि अश्वारूढो गजारूढः सुप्तो वा जागृतोऽपि वा शुचिष्मांश्च सदा ज्ञानि गुरुगीता जपेन तु यस्य तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाश स्थितात्मा परमात्मनि तथैव ज्ञानिजीवात्मा परमात्मनि लीयते ऐक्येन रमते ज्ञानी यत्र तत्र दिवानिशम् एवं विधो महामुक्तः सर्वदा वर्तते बुधः तस्य सर्वप्रयत्नेन भावभक्तिं करोति यः सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयं तस्य जिह्वाग्रे च सरस्वती अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिं प्राप्नुवन्ति भुक्तिं मुक्तिं न संशयाः सत्यं सत्यं पुनः सत्यं धर्मं सांख्यं मयोदितं गुरुगीता समं नास्ति सत्यं सत्यं वरानने एको देव एकधर्म एकनिष्ठा परन्तप गुरुः परतरं नान्यं नास्ति तत्त्वं गुरुपदपरं माता धन्या पिता धन्यो धन्यो वंशः कुलं तथा धन्या च वसुधा देवी गुरुभक्ति सुदुर्लभः शरीरमिन्द्रियं प्राणश्चार्थः स्वजनबान्धवाः माता पिता कुलं देवी गुरुरेव न संशयाः आकल्पं जन्मना कोट्या जपव्रत तपः क्रिया तत्सर्वं सफलं देवी गुरुसन्तोषमात्रताः विद्या तपो बलेनैव मन्दभाग्याशये नराः गुरुसेवां न कुर्वन्ति सत्यं सत्यं वरानने ब्रह्म विष्णु महेशाश्च देवर्षि पितृकिन्नराः सिद्धचारण्ययक्षाश्च अन्यपि मुनयो जनाः गुरुभावः परं तीर्थमन्यतीर्थं निरर्थकं सर्वतीर्थाश्रयं देवी पादाङ्गुष्ठं च वर्तते जपेन जयमाप्नोति चानन्तफलमाप्नुयात् हीनकर्म जजन् सर्वं स्थानानि चादमानि च उग्रध्यानं कुक्कुटस्थं हीनकर्म फलप्रदं गुरुगीता प्रयाणे वा संग्रामे रिपुसङ्कटे जपते जयमाप्नोति मरणे मुक्तिदायकं सर्वकर्म च सर्वत्र गुरुपुत्रस्य सिद्धति इदं रहस्यं न वाच्यं तवाग्रे कथितं मया सुगोप्यं च प्रयत्नेन मम त्वं च प्रियात्विति स्वामी मुख्यगणेशादि विष्णवादीनां च पार्वती मनसापि न वक्तव्यं सत्यं सत्यं वदाम्यहम् अतीव पक्वचित्ताय श्रद्धा भक्तियुताय च परवक्तव्यमिदं देवी ममात्मासि सदा प्रिये अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिके नरे मनसापि न वक्तव्या गुरुगीता कदाचन इति श्रीस्कन्दपुराणे उत्तरखण्डे ईश्वरपार्वती संवादे गुरुगीता समाप्ता श्रीगुरुदेव दत्तात्रेयार्पणमस्तु श्रीगुरुदेव दत्त